श्रीगणेशस्तोत्रम्। ओंकारमाद्यं प्रवदन्ति सन्तो वाचः श्रुतीनामपि ये गृह्णन्ति। गजाननं देवगणानताङ्घ्रिं भजेऽहं अर्धेन्दुकृतावतंसं। पादारविन्दार्चनतत्पराणां संसारदावानलभङ्गदक्षं। निरन्तरं निर्गतदानतोयस्तं नौमि विघ्नेश्वरमम्बुजाभं। कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां। निवारयन्तं निजकर्णतालैः को विस्मरेत् पुत्रमनङ्गशत्रोः। शम्भोर्जटाजूटनिवासि गङ्गा जलं समानीय कराम्बुजेन। लीलाभिराराच्छिवमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतोः पयोधरौ पर्वतराजपुत्र्याः। प्रक्षालयन्तं करशीकरेण मौग्धेन तन्नागमुखं भजामि। त्वया समुद्धृत्य गजास्य हस्तं शीकराः पुष्कररन्ध्रमुक्ताः। व्योमाङ्गने ते विचरन्ति ताराः कालात्मना मौक्तिकतुल्यभासः। क्रीडारते वारिनिधौ गजास्ये वेलामतिक्रामतिवारिपूरे। कल्पावसानं परिचिन्त्य देवाः कैलासनाथं श्रुतिभिः स्तुवन्ति। नागाननेनागकृतोत्तरीये क्रीडारते देवकुमारसङ्घैः। त्वयि क्षणं कालगतिं विहाय तौ प्रापतुः कन्दुकतामिनेन्दु। मदोल्लसत्पञ्चमुखैरजस्र मध्यापयन्तं सकलागमार्थान्। देवान् ऋषीन् भक्तजनैकमित्रं हेरम्ब कारुण्यमाश्रयामि। पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम्। अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेतः। येनार्पितं सत्यवती सुताय पुराणमालेख्य विषाणकोट्या। तं चन्द्रमौलेस्तनयं तपोभिः राराध्यमानन्दघनं भजामि। पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्तेः। नागात्मको वा पुरुषात्मको वेत्यभेद्यमाद्यं भज विघ्नराजम्। पाशाङ्कुशौभाग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तैः। मुक्ताफलाभैः पृथुषीकरौघैः सिञ्चन्तमङ्गं शिवयोर्भजामि। अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं। ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि। अंके स्थिताया
निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मरेराननाब्जं मदभैवनेन रुद्धं भजे विश्वविमोहनं तं। ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पम्। हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तत्कालयोगैस्तमहं प्रपद्ये। वेदान्तगीतं पुरुषं भजेऽहम् आत्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति। शम्भोः समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौग्ध्या दाकर्ष्टुकामः श्रियमातनोतु। विघ्नार्गलानां विनिपातनार्थं यं नारिकेलैः कदलीफलाद्यैः प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतं। फलश्रुतिः यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्या नयाये विधिना स्तुवन्ति ते सर्वलक्ष्मी निधयो भवन्ति। श्री गणेश स्तोत्रम्। ओंकारमाद्यं प्रवदन्ति संतो वाचः श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं अर्धेन्दुकृतावतंसं पादारविन्दार्चन तत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतोयैस्तं नौमि विघ्नेश्वरमम्बुजाभं कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालैः को विस्मरेत् पुत्रमनङ्गशत्रोः। शम्भोर्जटाजूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराच्छिवमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतोः पयोधरौ पर्वतराजपुत्र्याः प्रक्षालयन्तं करशीकरेण मौग्धेन तन्नागमुखं भजामि। त्वया समुद्धृत्य गजास्य हस्तं शीकराः पुष्कररन्ध्रमुक्ताः व्योमाङ्गने ते विचरन्ति ताराः कालात्मना मौक्तिकतुल्यभासः। क्रीडारते वारिनिधौ गजास्ये वेलामतिक्रामतिवारिपूरे कल्पावसानं परिचिन्त्य देवाः कैलासनाथं श्रुतिभिः स्तुवन्ति।
नागानने नागकृतोत्तरीये क्रीडारते देवकुमारसङ्घैः त्वयि क्षणं कालगतिं विहाय तौ प्रापतुः कन्दुकतामिनेन्दु मदोल्लसत्पञ्चमुखैरजस्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्ब कारुण्यमाश्रयामि पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेतः येनार्पितं सत्यवती सुताय पुराणमालेख्य विषाणकोट्या तं चन्द्रमौलेस्तनयं तपोभिः राराध्यमानन्दघनं भजामि पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्तेः नागात्मको वा पुरुषात्मको वेत्यभेद्यमाद्यं भज विघ्नराजम् पाशाङ्कुशौभाग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तैः मुक्ताफलाभैः पृथुषीकरौघैः सिञ्चन्तमङ्गं शिवयोर्भजामि अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि अङ्के स्थिताया निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मरेराननाब्जं मदभैवनेन रुद्धं भजे विश्वविमोहनं तं ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पं हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तत्कालयोगैस्तमहं प्रपद्ये वेदान्तगीतं पुरुषं भजेऽहम् आत्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति शम्भोः समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौग्ध्या दाकर्ष्टुकामः श्रियमातनोतु विघ्नार्गलानां विनिपातनार्थं यं नारिकेलैः कदलीफलाद्यैः प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतं फलश्रुतिः यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्या नयाये विधिना स्तुवन्ति ते सर्वलक्ष्मी निधयो भवन्ति।
श्रीगणेशस्तोत्रम् ओङ्कारमाद्यं प्रवदन्ति सन्तो वाचः श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं अर्धेन्दुकृतावतंसं पादारविन्दार्चनतत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतो यस्तं नौमि विघ्नेश्वरमम्बुजाभं कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालैः को विस्मरेत् पुत्रमनङ्गशत्रोः शम्भोर्जटाजूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराच्छिवमर्चयन्तं गजाननं भक्तियुता भजन्ति कुमारभुक्तौ पुनरात्महेतोः पयोधरौ पर्वतराजपुत्र्याः प्रक्षालयन्तं करशीकरेण मौग्धेन तन्नागमुखं भजामि त्वया समुद्धृत्य गजास्य हस्तं शीकराः पुष्कररन्ध्रमुक्ताः व्योमाङ्गने ते विचरन्ति ताराः कालात्मना मौक्तिकतुल्यभासः क्रीडारते वारिनिधौ गजास्ये वेलामतिक्रामतिवारिपूरे कल्पावसानं परिचिन्त्य देवाः कैलासनाथं श्रुतिभिः स्तुवन्ति नागाननेनागकृतोत्तरीये क्रीडारते देवकुमारसङ्घैः त्वयि क्षणं कालगतिं विहाय तौ प्रापतुः कन्दुकतामिनेन्दु मदोल्लसत्पञ्चमुखैरजस्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्ब कारुण्यमाश्रयामि पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेतः येनार्पितं सत्यवती सुताय पुराणमालेख्य विषाणकोट्या तं चन्द्रमौलेस्तनयं तपोभिः राराध्यमानन्दघनं भजामि पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्तेः नागात्मको वा पुरुषात्मको वेत्यभेद्यमाद्यं भज विघ्नराजम् पाशाङ्कुशौभाग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तैः मुक्ताफलाभैः प्रथुषीकरौघैः सिञ्चन्तमङ्गं शिवयोर्भजामि अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि। अङ्के स्थिताया
निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मरेराननाब्जं मदभैवनेन रुद्धं भजे विश्वविमोहनं तं। ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पं। हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तत्कालयोगैस्तमहं प्रपद्ये। वेदान्तगीतं पुरुषं भजेऽहम् आत्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति। शम्भोः समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौग्ध्या दाकर्ष्टुकामः श्रियमातनोतु। विघ्नार्गलानां विनिपातनार्थं यं नारिकेलैः कदलीफलाद्यैः प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतं। फलश्रुतिः यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्या नयाये विधिना स्तुवन्ति ते सर्वलक्ष्मी निधयो भवन्ति। श्री गणेश स्तोत्रम्। ओंकारमाद्यं प्रवदन्ति सन्तो वाचः श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं अर्धेन्दुकृतावतंसं पादारविन्दार्चन तत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतोयैस्तं नौमि विघ्नेश्वरमम्बुजाभं कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालैः को विस्मरेत् पुत्रमनङ्गशत्रोः। शम्भोर्जटाजूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराच्छिवमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतोः पयोधरौ पर्वतराजपुत्र्याः प्रक्षालयन्तं करशीकरेण मौग्धेन तन्नागमुखं भजामि। त्वया समुद्धृत्य गजास्य हस्तं शीकराः पुष्कररन्ध्रमुक्ताः व्योमाङ्गने ते विचरन्ति ताराः कालात्मना मौक्तिकतुल्यभासः। क्रीडारते वारिनिधौ गजास्ये वेलामतिक्रामतिवारिपूरे कल्पावसानं परिचिन्त्य देवाः कैलासनाथं श्रुतिभिः स्तुवन्ति।
नागाननेनागकृतोत्तरीये क्रीडारते देवकुमारसङ्घैः त्वयि क्षणं कालगतिं विहाय तौ प्रापतुः कन्दुकतामिनेन्दु मदोल्लसत्पञ्चमुखैरजस्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्ब कारुण्यमाश्रयामि पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेतः येनार्पितं सत्यवती सुताय पुराणमालेख्य विषाणकोट्या तं चन्द्रमौलेस्तनयं तपोभिः राराध्यमानन्दघनं भजामि पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्तेः नागात्मको वा पुरुषात्मको वेत्यभेद्यमाद्यं भज विघ्नराजम् पाशाङ्कुशौभाग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तैः मुक्ताफलाभैः पृथुषीकरौघैः सिञ्चन्तमङ्गं शिवयोर्भजामि अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि अङ्के स्थिताया निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मरेराननाब्जं मदभैवनेन रुद्धं भजे विश्वविमोहनं तं ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पम् हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तत्कालयोगैस्तमहं प्रपद्ये वेदान्तगीतं पुरुषं भजेऽहम् आत्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति शम्भोः समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौग्ध्या दाकर्ष्टुकामः श्रियमातनोतु विघ्नार्गलानां विनिपातनार्थं यं नारिकेलैः कदलीफलाद्यैः प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतं फलश्रुतिः यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्या नयाये विधिना स्तुवन्ति ते सर्वलक्ष्मी निधयो भवन्ति।
श्रीगणेशस्तोत्रम् ओङ्कारमाद्यं प्रवदन्ति सन्तो वाचः श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं अर्धेन्दुकृतावतंसं पादारविन्दार्चनतत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतो यस्तं नौमि विघ्नेश्वरमम्बुजाभं कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालैः को विस्मरेत् पुत्रमनङ्गशत्रोः शम्भोर्जटाजूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराच्छिवमर्चयन्तं गजाननं भक्तियुता भजन्ति कुमारभुक्तौ पुनरात्महेतोः पयोधरौ पर्वतराजपुत्र्याः प्रक्षालयन्तं करशीकरेण मौग्धेन तन्नागमुखं भजामि त्वया समुद्धृत्य गजास्य हस्तं शीकराः पुष्कररन्ध्रमुक्ताः व्योमाङ्गने ते विचरन्ति ताराः कालात्मनामौक्तिकतुल्यभासः क्रीडारते वारिनिधौ गजास्ये वेलामतिक्रामतिवारिपूरे कल्पावसानं परिचिन्त्य देवाः कैलासनाथं श्रुतिभिः स्तुवन्ति नागाननेनागकृतोत्तरीये क्रीडारते देवकुमारसङ्घैः त्वयि क्षणं कालगतिं विहाय तौ प्रापतुः कन्दुकतामिनेन्दु मदोल्लसत्पञ्चमुखैरजस्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्ब कारुण्यमाश्रयामि पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेतः येनार्पितं सत्यवती सुताय पुराणमालेख्य विषाणकोट्या तं चन्द्रमौलेस्तनयं तपोभिः राराध्यमानन्दघनं भजामि पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्तेः नागात्मको वा पुरुषात्मको वेत्यभेद्यमाद्यं भज विघ्नराजम् पाशाङ्कुशौभाग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तैः मुक्ताफलाभैः प्रथुषीकरौघैः सिञ्चन्तमङ्गं शिवयोर्भजामि अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि। अङ्के स्थिताया
निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मरेराननाब्जं मदभैवनेन रुद्धं भजे विश्वविमोहनं तं। ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पं। हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तत्कालयोगैस्तमहं प्रपद्ये। वेदान्तगीतं पुरुषं भजेऽहम् आत्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति। शम्भोः समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौग्ध्या दाकर्ष्टुकामः श्रियमातनोतु। विघ्नार्गलानां विनिपातनार्थं यं नारिकेलैः कदलीफलाद्यैः प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतं। फलश्रुतिः यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्या नयाये विधिना स्तुवन्ति ते सर्वलक्ष्मी निधयो भवन्ति। श्री गणेश स्तोत्रम्। ओंकारमाद्यं प्रवदन्ति संतो वाचः श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं अर्धेन्दुकृतावतंसं पादारविन्दार्चन तत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतोयैस्तं नौमि विघ्नेश्वरमम्बुजाभं कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालैः को विस्मरेत् पुत्रमनङ्गशत्रोः। शम्भोर्जटाजूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराच्छिवमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतोः पयोधरौ पर्वतराजपुत्र्याः प्रक्षालयन्तं करशीकरेण मौग्धेन तन्नागमुखं भजामि। त्वया समुद्धृत्य गजास्य हस्तं शीकराः पुष्कररन्ध्रमुक्ताः व्योमाङ्गने ते विचरन्ति ताराः कालात्मना मौक्तिकतुल्यभासः। क्रीडारते वारिनिधौ गजास्ये वेलामतिक्रामतिवारिपूरे कल्पावसानं परिचिन्त्य देवाः कैलासनाथं श्रुतिभिः स्तुवन्ति।
नागाननेनागकृतोत्तरीये क्रीडारते देवकुमारसङ्घैः त्वयि क्षणं कालगतिं विहाय तौ प्रापतुः कन्दुकतामिनेन्दु मदोल्लसत्पञ्चमुखैरजस्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्ब कारुण्यमाश्रयामि पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेतः येनार्पितं सत्यवती सुताय पुराणमालेख्य विषाणकोट्या तं चन्द्रमौलेस्तनयं तपोभिः राराध्यमानन्दघनं भजामि पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्तेः नागात्मको वा पुरुषात्मको वेत्यभेद्यमाद्यं भज विघ्नराजम् पाशाङ्कुशौभाग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तैः मुक्ताफलाभैः पृथुषीकरौघैः सिञ्चन्तमङ्गं शिवयोर्भजामि अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि अङ्के स्थिताया निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मरेराननाब्जं मदभैवनेन रुद्धं भजे विश्वविमोहनं तं ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पम् हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तत्कालयोगैस्तमहं प्रपद्ये वेदान्तगीतं पुरुषं भजेऽहम् आत्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति शम्भोः समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौग्ध्या दाकर्ष्टुकामः श्रियमातनोतु विघ्नार्गलानां विनिपातनार्थं यं नारिकेलैः कदलीफलाद्यैः प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतं फलश्रुतिः यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्या नयाये विधिना स्तुवन्ति ते सर्वलक्ष्मी निधयो भवन्ति।